धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुषव मामका पाण्डवाश्चैव किं कुर्वत सञ्जय। दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत्। पश्यतां पाण्डुपुत्राणामाचार्यमहतीं चमूं विबुधां वीरपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महिश्वासा भीमार्जुनसमायुधि विबुधानो विराटस्य द्रुपदस्य महारथ। दृष्टकेतुश्चकितान् काशीराजस्य वीर्यवान् पुरुजित् कुन्तीभोजस्य शैवस्य नरपुङ्गव। युधामन्युस्य विक्रान्त उत्तमौजास्य वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्वैव महारथा। अस्माकं तु विशिष्टाय तन्निबोधद्विजोत्तम। नायका मम सैन्यस्य संज्ञातान् ब्रवीमि। भवान् भीष्मस्य कर्णस्य कृपस्य समितिञ्जय अश्वत्थामा विकर्णस्य सोमदत्तेस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदा। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तीदमेतेषां बलं भीमाभिरक्षितम्। आयनेषु च सर्वेषु यथा भागमवस्थिता भीष्ममेवाभिरक्षन्तु भवन्तः सर्वैव हि। तस्य सञ्जनयन् हर्ष कुरु वृद्धपितामह सिंहनादौ विनोदच्च शङ्खान् दद्मो प्रतापवान्।